श्री परमात्मने नमः। चतुर्दशोऽध्यायः। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गतः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागतः सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति यः तासां ब्रह्ममहद्योनि रहं बीजप्रदपिता सत्वं रजस्तम इति गुणा प्रकृतिसम्भवः निबध्नन्ति महाबाहो देहिनमव्ययम् तत्र सत्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजोरागात्मकं विद्धि कृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिना नमस्त्वं ज्ञानजं बुद्धि मोहनं सर्वदेहिना प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्वं सुखे संजयति रजकर्मणि भारत ज्ञानमावृत्य तु तम प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्वं भवति भारत रजसत्वं तमश्चैव तमसत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्या विरुद्धं सत्वमित्युत लोभप्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विरुद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विरुद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदां लोकान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनतमसि
मूढयोनिषु जायते मूढयोनिषु जायते कर्मणः सुकृतस्याहुः कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखं रजसस्तु फलं दुःखं ज्ञानं तमसः फलं ज्ञानं तमसः फलं सत्त्वात् संजायते ज्ञानं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च रजसो लोभ एव च प्रमादमोहो तमसो प्रमादमोहो तमसो भवतो ज्ञानमेव च भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसः मध्ये तिष्ठन्ति राजसः जघन्यगुणवृत्तिस्था जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसः अधो गच्छन्ति तामसः नान्यं गुणेभ्यः कर्तारं नान्यगुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति यदा दृष्टानुपश्यति गुणेभ्यश्च परं वेत्ति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रिन् गुणानेतानतीत्यत्रिन् देही देहसमुद्भवान् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर् जन्म मृत्युजरा दुःखैः मुक्तो मृतमश्नुते विमुक्तो व्रतमश्नुते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गै स्त्रीन् गुणानेता कैलिङ्गे श्रीन् गुणानेता नीतो भवति प्रभो नतीतो भवति प्रभो किमाचार कथं चैतां किमाचार कथं चेतान् गुणानतिवर्तते श्रीगुणानतिवर्तते श्रीभगवानुवाच श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न देष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति न निवृत्तानि काङ्क्षति उदासीनवदासीनो उदासीनवदासीनो पुनर्यो न विचाल्यते पुनर्यो न विचाल्यते पुनावर्तन्त इत्येव पुनावर्तन्त इत्येव योऽवतिष्ठति नेङ्गते यो वत्यष्टति नेङ्गते समदुःखसुखस्वस्थः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः प्रियप्रिया प्रियो धीरस् तुल्यनिन्दात्मसंस्तुतिः तुल्यनिन्दारसंस्तुतिः मानापमानयोस्तुल्यः मानापमानय तुल्यो तुल्यो विद्रारिपक्षयो तुल्यो विद्रारिपेक्षयो सर्वारम्भपरित्यागी सर्वारम्भ परित्यागी गुणातीतः स उच्यते गुणातीतः स उच्यते वाञ्छयोऽव्यभिचारेण वाञ्छयो व्यभिचारेण भक्तियोगेन सेवते भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाः ब्रह्मणो हि प्रतिष्ठाः ममृतस्याव्ययस्य च ममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च सुखैकैकान्तिकस्य च सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे